रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृहेहता सुवर्णे मणिकण्डरत्नरचिते पात्रे धृतं पायसम् भक्ष्यं पञ्चविधं पयोदधितम् रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचिता भक्त्या प्रभो श्रीकुरु छत्ररतामरयोरुगं गजनकम् चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकालकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणते स्तुतिर्बहुविधाः एतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजा गृहाणा प्रभो आत्मातं गिरिजामति सहचराः प्राणा शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदयो प्रदक्षिणविधिः स्तोत्राणि सर्व